अशेषशैलशायिने इति श्लोके सिद्धान्तः संग्रहेण प्रतिपादितः स च अधुना यथा शक्ति विस्तरेण अत्र वक्तुम् उपक्रमते आचार्यः भगवान् भाष्यकारः अत्र अशेष जगद्धित अनुशासन श्रुति निकर शिरसि समधिगतोऽयमर्थः इति अत्र अशेष जगत् अत्र भगवतः एवमस्ति भगवद्गीतोपनिषत्सु एवम् अनुगृहीतं भगवता न द्वेष्योऽस्ति न च न मे प्रियः इति न द्वेष्योऽस्ति न मे प्रियः इति तस्य द्वेष्योऽपि नास्ति प्रियोऽपि नास्ति सर्वे तस्य समाना एव अतः सर्वहित निरूपणार्थमेव शास्त्रं तावत् प्रवर्तितं भगवता अत्र अतः अशेष जगद्धित अनुशासनं जगतः हितं हितं नाम उपायः उपेयश्च एतद्द्वयमपि अत्र उक्तं भवति अतः अशेष जगतः हित तद् अनुशासनं करोति किं करोति शास्त्रं करोति इति वक्तव्यम् अतः अत्र अनुशासनं नाम विविच्य ज्ञापनम् इत्युक्तं तात्पर्यदीपिकायां विविच्य ज्ञापनम् अत्र रचनानुभवत्यधिकरणे भगवता भाष्यकृता व्यतिरेकानवस्थितेश्च अनपेक्षत्वात् इति सूत्रभाष्ये भाषितमेवम् इमानि समीचीनानि कर्माणि इमानि असमीचीनानि इत्येवं रीत्या नाम शास्त्राणि एवमेव प्रतिपादयन्ति अस्मत्कृते मातापितृसहस्रेभ्योऽपि वत्सलतरं शास्त्रम् यदि भगवता भाष्यकृता भाषितं श्रीभाष्ये गीताभाष्ये च तत्र तात्पर्यचन्द्रिकायाम् एवम् अनुगृहीतं मातापितृसहस्रशब्देन किमुच्यते इति चेत् अस्माकं तावत् कोटानुकोटि जन्म प्राप्तं भवति तेषु जन्मसु बहवः मातरः पितरश्च अतः तेभ्यः अपि सहस्र मातृभ्यः पितृभ्यः अपि वत्सलतरं शास्त्रम् इति अतः विविच्य ज्ञापयति इत्यर्थः अतः जगद्धित अनुशासन श्रुतिः नाम श्रूयते नित्यम् इति उत्पत्त्या श्रुतिः नित्यं श्रूयते इत्युच्यते एवं च अपौरुषेय इत्यर्थः अपौरुषेयत्वम् अङ्गीकृतं चेत् वेदस्य कारणदोषबाधकज्ञानादिकं नास्ति इत्युच्यते एतत् मीमांसकैरपि अङ्गीकृत एव अस्माभिरपि अङ्गीकृतः किं बहुना अद्वैतिभिरपि अङ्गीकृतः तत्तु आपेक्षिकमिति वदन्ति ते वयं तु सर्वात्मना नित्यत्वम् अस्ति इत्येव वदामः नित्यत्व उपपादनं तु अन्यथा भवति अस्माकं क्रमस्य नित्यत्वम् अङ्गीकृतं वेदक्रमस्य नित्यत्वम् अङ्गीकृतं मीमांसकैः वेदस्वरूपस्य नित्यत्वम् अङ्गीकृतं नाम वर्णा एव शब्दाः शब्दराशिरेव वेदः अतः शब्दोऽपि नित्यः वेदोऽपि नित्यः इति वदन्ति वयं किं वदामः वेदः शब्दो नाम आकाशगुणः अतः आकाशस्यापि प्रलये नाशः भवति अतः वेदोऽपि नष्ट एव भवति परन्तु भगवान् किं करोति पूर्व अनुस्यूतितः सर्वं स्मृत्वा उपदिशति इति उच्यते अदेव तत्त्वमुक्ताकलापे आचार्यैः अपि कृतम् ईशोऽपि अध्यापको नः परमतचकितैः वर्णनित्यत्वमुक्तम् इत्युक्तम् अतः ईशोऽपि अध्यापक एव अस्माकं न तु वेदस्रष्टा न भवति वेद अध्यापक एव अस्माकम् इति अस्माभिः अङ्गीक्रियते तदस्तु अतः श्रूयते नित्यम् इति कृत्वा अत्र वेदस्य नित्यत्वम् अपौरुषेयत्वादेव तस्य दोषादिकं नास्ति इति लोके पुरुषगत दोषाः
तत्प्रयुक्तवाक्येषु दृश्यन्ते परन्तु वेदे पुरुषस्यैव अभावात् अत्र दोषाः नैव भवन्ति। दोषाः न भवन्ति चेत् अनादिनिधनम् अनादिनिधनवाक्येषः वागसृष्टा स्वयंभवा इत्युच्यते। एवञ्च तादृशः शब्दराशिः वेदः। अतः अनेन श्रुति तत्रापि श्रुतिनिकर इत्यनेन बहुशाखाः अनन्ता वै वेदाः इत्युच्यन्ते। एवञ्च वेदाः अनन्ताः बहुशाखाश्च। तत्रापि शिरसि इत्युच्यते। शिरसि नाम उपनिषद्भागे इत्यर्थः। उपनिषद्भागे अत्र परदेवता पारमार्थ्यम् उपनिषद्भागे एव निर्णीतं भवति इति। श्रीमति भाष्ये श्रुति शिरसि विदीप्ते इत्युक्तम्। तत्र सुखप्रकाशिका किमर्थं श्रुति शिरसि विदीप्ते इति दीप्ते इति अलम् इति चेत् कर्मकाण्डे अग्निः सूर्यः इन्द्रः एवमेव तत्र दीप्तः देवः। परन्तु अत्र विदीप्तः नारायणशब्देन विष्णुशब्देन एवञ्च सर्व असाधारण वाचिना नारायणशब्देन अत्र विदीप्तः भवति इति तत्र शुभप्रकाशिकायाम् अभिहितं विदीप्ते इत्यस्य। अतः एवम् अत्रापि श्रुतिनिकर शिरसि उपनिषद्भागे इत्यर्थः। उपनिषद्भागे अत्र निर्णीतोऽयं विषयः किमिति समधिगतोऽयम् अर्थः। सम्यक् अधीतः समधिगतः अयम् अर्थः। कः अर्थः इति चेत् जीव परमात्म याथात्म्य ज्ञानपूर्वक वर्णाश्रम धर्म इति कर्तव्यताक परम पुरुष चरण युगल ध्यान अर्चन प्रणामादिः अत्यर्थ प्रियः तत्प्राप्ति फलः इति। अत्र किमुच्यते जीव परमात्म याथात्म्य ज्ञानपूर्वक इति। मुमुक्षुः अस्ति चेत् तेन किम् अवगन्तव्यम् इति चेत् तत्त्वत्रय अवगमनम् अथवा अर्थपञ्चकम् अवश्यम् अवगन्तव्यं भवति इति सम्प्रदाये सिद्धान्ते च अङ्गीक्रियते। एवञ्च भोक्ता भोग्यं प्रेरितारं च मत्वा जुष्टस्ततस्तेन अमृतत्वमेति इति वाक्यमपि अस्ति। एवञ्च भोक्ता जीवः भोग्यम् अचेतनम् एवं प्रेरिता च भगवान्। एतत् सर्वं ज्ञात्वा नाम उपास्य अनन्तरं जुष्टः सन्तुष्टः सन् ततः तेन अमृतत्वमेति अमृतत्वं प्राप्नोति इत्येवं उच्यते अत्र। अतः जीव परमात्म याथात्म्य इत्युक्तम्। भगवद्गीतासु 13 आरम्भे एव एवम् अभिहितम्। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत इति अनुगृहीतं भगवता। एवञ्च क्षेत्रं नाम अचेतनं क्षेत्रज्ञः जीवः क्षेत्रज्ञं चापि माम् इत्यनेन क्षेत्रज्ञ शरीरी अन्तर्यामी भगवान् इत्यर्थः। एवञ्च अत्र त्रयाणामपि अवगतिः आवश्यकी भवति इत्युच्यते अत्र। एवञ्च जीव परमात्म याथात्म्यम् आवश्यकम्। न तु लोके कथमस्ति अहं देवः अहं ब्राह्मणः अहं मनुष्यः इति देहात्मभ्रमः भवति स्वतन्त्रात्मभ्रमः भवति। तादृश याथात्म्यम् अत्र नैव विवक्षितं भवति इत्युच्यते। अतः आत्मस्वरूपस्य विवेकः एवं परमात्मस्वरूपस्य विवेकः एतद्द्वयमपि अत्र उक्तम्। तदनन्तरं ज्ञानपूर्वक इत्युक्तम्। ज्ञानपूर्वक इत्यनेन केचन किं वदन्ति वाक्यार्थज्ञानमेव उपायः इति वदन्ति। वाक्यार्थज्ञानेनैव मोक्षः प्राप्यते तत्त्वमसि इति वाक्येन यः अर्थः अवगम्यते तेनैव अर्थेन मोक्षः प्राप्यते इति केचन वदन्ति। वयं तु किं वदामः एवं न।
तद् ज्ञानमपि अन्यदेव तद् भवति। यतः उपाय विभागाधिकारे श्रीमद्रहस्यत्रयसारे एवम् अनुगृहीतम् आचार्यैः। उपाय ज्ञान विकास विशेष एव उपेयमावद् ஒரு ஞான விகாசமேவ விகாச விசேஷமேவ इत्युच्यते। अत्र उपायः उपेयश्च ज्ञान विकास एव इत्युच्यते। अयमर्थः। सिद्धान्ते ज्ञानमेव बह्ववस्थापन्नं भवति। लोके अयम् इच्छति, अयं जानाति, अयं प्रयतते, अयं करोति, अयं द्वेष्टि, एवं रीत्या वयं शब्दं प्रयुञ्जामहे। पश्यतु अत्र अयं द्वेष्टि इति द्वेषः, एवम् अयं प्रीत्या पश्यति इति प्रीतिः। एतत् सर्वं ज्ञानविशेष एव, ज्ञानस्य अवस्थाविशेष एव। सिद्धान्ते वैशेषिकाः अपि एवमेव अङ्गीकुर्वन्ति। अत्र तत्त्वमतकलापे अद्रव्यसरे एवम् अभिहितम्। इच्छा ज्ञानप्रयत्नाः सुखम् इतरतपि ज्ञानतो नातिरिक्ताः इति अनुगृहीतम् आचार्यैः। अत्र इच्छा, द्वेषः, प्रयत्नः, सुखं, दुःखम् एतत् सर्वं ज्ञानस्य अवस्थाविशेषः एव। ज्ञानस्य अवस्थाविशेषः एव खलु। एवञ्च उपायोऽपि नाम उपासनात्मकं ज्ञानम् इत्युच्यते। ज्ञानं सामान्यतः श्रवणं भवति, अनन्तरं मननं भवति। आचार्यमुखात् यद् गृहीतं तत् श्रवणम् इति शब्देन उच्यते। तदनन्तरं मननं भवति। आचार्येण यदुक्तं तद् युक्तितः प्रतिष्ठाप्यते खलु मनसि, अतः तत् मननम् इत्युच्यते। तदनन्तरमेव अनवरतभावना निदिध्यासनम् इत्युच्यते। एवञ्च श्रवणं तद् ज्ञानमेव, मननं तदपि ज्ञानमेव, निदिध्यासनमपि ज्ञानमेव, परन्तु भेदः अस्ति। अवस्थाविशेषस्य सत्त्वात् तत्र भेदः अस्ति इत्युच्यते। एवञ्च ज्ञानपूर्वक इत्युक्तम्। ज्ञानपूर्वक इत्यनेन साधारणज्ञानं शास्त्रजन्यं ज्ञानम् इत्युच्यते। परन्तु उपासनात्मकं ज्ञानं तु ध्यानरूपम् इत्युच्यते। अत एव मुण्डकोपनिषदि द्वे विद्ये वेदितव्ये परा च इति। परा विद्या अपरा विद्या। अपरा विद्या एव ऋग्वेदः यजुर्वेदः इति शास्त्रजन्यं ज्ञानं, तत् परोक्षज्ञानम् इत्युच्यते। परोक्षज्ञानस्य तत्र किमुच्यते अस्माभिः? अपरा विद्या इत्युच्यते। परन्तु शास्त्रजन्यज्ञानेन यद् उपासनात्मकं ज्ञानं जायते तस्य तु परा विद्या, तस्य फलं तु मोक्षावाप्तिः इत्युच्यते। एवञ्च ज्ञानपूर्वक एतेन वाक्यार्थज्ञानस्य उपायत्वं ये वदन्ति ते निरस्ताः अत्र भवन्ति इत्युच्यते। ज्ञानपूर्वक वर्णाश्रमधर्म इति कर्तव्यताक, वर्णाश्रमधर्म इति कर्तव्यताकत्वम् अत्र मीमांसकैः एवम् अङ्गीक्रियते। किं भावयेत्, केन भावयेत्, कथं भावयेत् इति। किं भावयेत्? स्वर्गं भावयेत्। केन भावयेत्? यागेन भावयेत्। कथं भावयेत्? प्रयाजादि अङ्गजातेन भावयेत् इति। अत्रापि किं भावयेत्? मोक्षं भावयेत्, ब्रह्म भावयेत्, ब्रह्म प्राप्नुयात् इत्यर्थः। केन भावयेत्? उपासनेन भावयेत्। कथं भावयेत् इति चेत् वर्णाश्रमधर्म इति कर्तव्यताक इत्युच्यते। वर्णाश्रमधर्माणाम् इति कर्तव्यताकत्वम् अत्र उक्तं भवति इति। एवञ्च इति कर्तव्यता आकाङ्क्षायां वर्णाश्रमादयः वर्णाश्रमधर्माः अत्र अन्वयं प्राप्नुवन्ति। एवं किमर्थमेवम् उच्यते इति चेत् कर्मैव मास्तु इति केचन वदन्ति। कर्म मास्तु इति। अन्ये पुनः कर्म समुचितादेव ज्ञानात् अपवर्गश्रुतेः इति भास्करवेदान्तिनः यादवप्रकाशाश्च वदन्ति।
तदपि न खण्ड्यते आचार्यैः, तदपि नैव अङ्गीक्रियते। नाम कर्माङ्गक उपासनेनैव मोक्षप्राप्तिः इति अत्र सिद्धान्तः उच्यते अस्माभिः। अतः वर्णाश्रमधर्म इति कर्तव्यताक परमपुरुष इति। परमपुरुषत्वं नाम उभयविभूतिनाथत्वम्, उभयलिङ्गत्व वैशिष्ट्यम्, एतत् सर्वम् अत्र अङ्गीकृतम्। साधारण पुरुषापेक्षया परमपुरुषः परदेवता पारमार्थ्य ज्ञानसिद्धः इत्यर्थः। परमपुरुषः तस्य चरणयुगल ध्यान अर्चन प्रणामादिः। ध्यानं मानसिकम्, एवं अर्चनं कायिक वाचिकम्, एवं प्रणामादिः कायिकं भवति। आदिशब्देन संकीर्तनादिकं सर्वम्। अत्र यांस विशेषः। केचित् तु कलौ संकीर्त्य केशवं, कलौ केशवकीर्तनम्, एवं रीत्या संकीर्तनेनैव सर्वावाप्तिः फलावाप्तिः इति केचन वदेयुः। केचित् तु केवलं ज्ञानेनैव ब्रह्मप्राप्तिः इति वदेयुः। एवं रीत्या ये वदन्ति तेषां खण्डनार्थम् एतत् सर्वम् उपासनशरीरभूताः इत्युच्यते आचार्यैः। उपासने शरीराङ्गं भवति इत्यर्थः। एतत् सर्वम् अङ्गजातम्। अतः एतत् अङ्गक उपासनं मोक्षप्राप्तिफलकम् इत्युच्यते। तावदेव अत्र। अतः अर्चन प्रणामादिः स च अत्यर्थप्रियः। अत्यर्थप्रियः प्रियो हि ज्ञानिनो अत्यर्थम्, अहं स च मम प्रियः इत्युच्यते। अत्र भाष्ये एवमभिहितं स्वयमपि अत्यर्थप्रिया यस्य इति। अतः उपासनात्मकं ज्ञानमस्ति खलु, एतदपि अत्यर्थप्रियं भवति इत्युच्यते। भगवतः अत्यर्थप्रियमेतत्। अतः अत्यर्थप्रियः तत्प्राप्तिफलः, तत्प्राप्ति मोक्षप्राप्तिफलः इति। मोक्षप्राप्तिफलवान् भवति इत्यर्थः। मोक्षप्राप्तिः आवश्यकी चेत् अत्र उपासनम् अनुष्ठेयम्। उपासनं च कीदृशं भवति इति चेत् वर्णाश्रमधर्म इति कर्तव्यताकं भवति। तत्रापि ध्यानम् अर्चनम् एवं कीर्तनं प्रणामादिकम् एतत् सर्वमपि तत्र अङ्गं भवति। एतादृशमेव उपासनम् इत्युच्यते। उपासनं नाम केवल ध्यानमात्रं न भवति। तत्तत् कालानुगुण्येन तत्तद् अनुष्ठानं भवति इत्यर्थः। एवञ्च तादृशमेव मोक्षप्राप्तिफलकम् उपायत्वेन अङ्गीक्रियते सिद्धान्ते इति। तस्यापि वैशिष्ट्यम् उच्यते। अस्य जीवात्मनः अनादि अविद्या संचित पुण्यपापरूप कर्म प्रवाह हेतुक ब्रह्मादि सुर नर तिर्यक् स्थावरात्मक चतुर्विध देह प्रवेश कृत अस्य जीवात्मनः कौस्तुभस्थानीयः जीवात्मा तस्य अनादि अविद्या संचित किं पुण्यरूपं पापरूपं च फलम् इत्यर्थः। पुण्यपापरूप कर्म प्रवाह न कर्म अविभागादिति चेत् न अनादित्वात् उपपद्यते चापि उपलभ्यते च इति सूत्रकारेण स्वयम् अभिहितम्। जीवः अनादिः, कर्म अनादि, तस्य प्रवाहस्यापि अनादित्वमेव अङ्गीकृतम्। अतः अत्र पुण्यपापरूप कर्म प्रवाह हेतुक तद् हेतुक तेनैव हेतुना ब्रह्मादि सुर देव जन्म एवं नर तिर्यक् स्थावरात्मक चतुर्विध देह प्रवेश कृतः। चतुर्विध देह प्रवेश कृतः किं भवति? तत्तत् अभिमान जनित अवर्जनीय भव भय विध्वंसनाय तत्तद् अभिमान जनित देहात्म अभिमानं भवति। देहात्म अभिमानेनैव अहं देवः अहं मनुष्यः एतादृश आकार देहात्म भ्रमः भवति।
एवं स्वतन्त्रात्म भ्रमोऽपि भवति। एतेनैव भवभयं भवति, संसारभयं भवति। अतः जनित अवर्जनीयं, तद् अवर्जनीयमेव भवति। अतः अवर्जनीय भवभय विध्वंसनाय, संसार भीति विध्वंसनाय देहातिरिक्त आत्मस्वरूप तत्स्वभाव तदन्तर्यामि परमात्मस्वरूप तत्स्वभाव तदुपासन तत्फलभूत। एवं तत्र किं किम् अवगन्तव्यमिति अत्र पुनः विस्तरेण उच्यते। देहातिरिक्त आत्मस्वरूपं पञ्चाग्निविद्यायां किमुक्तम् इति चेत् देह नाम अचित् वियुक्त स्वरूपम् अवगन्तव्यम् इत्युक्तम्। अचित् वियुक्त परमा जीवात्मस्वरूपं शुद्धात्मस्वरूपम् अवगन्तव्यम्। तदनन्तरं तद् अन्तर्यामि स्वरूपमपि अवगन्तव्यम् इत्युक्तम्। एवञ्च एवम् अत्रापि देहातिरिक्त आत्मस्वरूपम् अवगन्तव्यम्। तदनन्तरं तत्स्वभाव, तस्य स्वभावः कीदृशः नाम धर्मभूतज्ञानवान् अयम् इति ज्ञातव्यम्। तदनन्तरं तदन्तर्यामि, तदन्तर्यामि कः परमात्मस्वरूप तत्स्वभाव, तस्य स्वभावः निरतिशय आनन्दवत्वं तस्य भवति इत्यादिकम्। अनन्तरं तत्स्वभाव तद् उपासन तत्फलभूत आत्मस्वरूप आविर्भावपूर्वक, आत्मस्वरूप आविर्भावपूर्वक नाम अत्र कर्मयोगः ज्ञानयोगः प्रथमषट्केण अभिहितः भगवद्गीताभाष्ये भगवद्गीतायां। तेन किं भवति इति चेत् अत्र कर्मज्ञानेन मनोनैर्मल्यं जायते, तेन ज्ञानयोगे प्रवर्तते, ज्ञानयोगेन आत्मसाक्षात्कारः भवति, आत्मसाक्षात्कारेण भक्तियोगे प्रवर्तते, भक्तियोगे प्रवर्तते चेत् परमात्मस्वरूपध्यानं भवति। तेन च स्वस्वरूप आविर्भावपूर्वक परमात्मस्वरूपावाप्तिः भवति, तदनुभवश्च भवति इति सिद्धान्ते अङ्गीक्रियते। एवञ्च कैवल्यम् अस्ति, कैवल्यमात्रं मोक्षो नास्ति। कैवल्यं नाम सोऽपि संसारे एव अन्तर्भवति इति श्रीदेशिकचरणानां सिद्धान्तः। संसारे एव अन्तर्भवति कैवल्यम्। अत एव असारम् अल्पसारं च सारं सारतरं त्यजेत् इति सारतरशब्देन कैवल्यं तत्र निर्दिष्टम्। भजे सारतमं शास्त्रे रत्नाकर इवामृतम् इति सारनिष्कर्षाधिकारे आचार्यैः अनुगृहीतोऽयं श्लोकः। अतः सारतरं कैवल्यमपि त्यजेत् अयं पुरुषः, साक्षात् परमात्मस्वरूपमेव आवश्यकम्, तदेव अनुभोक्तव्यम्। तत्र आनुषङ्गिकरूपेण स्वात्म आविर्भावोऽपि भवति इत्युच्यते। अतः अत्र आत्मस्वरूप पूर्वक अनवधिक अतिशय आनंद ब्रह्मानुभव ज्ञापने प्रवृत्तं हि वेदांत वाक्यजातम्। वेदांत वाक्यजातं सर्वम् एतादृश परमात्मा अनुभवः, निरतिशय आनंद अनवधिकातिशय आनंद ब्रह्मानुभव बोधने एव वेदांत वाक्यजातं सर्वं प्रवृत्तम् इत्युच्यते। अतएव ब्रह्ममीमांसा इत्येव नाम। यद्यपि जीवस्वरूपं तत्र विवेचितम्, अचेतनस्वरूपं विवेचितं, तत्र सर्वमपि विचारितमेव, तथापि सर्वं ब्रह्मानुबन्धतया एव अङ्गीक्रियते, ब्रह्मानुबन्धि सर्वम्। अतः ब्रह्ममीमांसा एव। अतः सर्वमपि वेदान्तजातं ब्रह्मैव प्रतिपादयन्ति इत्येव अर्थः। अतः तद् अनुभवे एव तावत्पर्यन्तं गन्तव्यं, मोक्षावाप्तिपर्यन्तं गन्तव्यम् इति उच्यते अत्र। अतः तद् कुत्र अस्ति? तत्त्वमसि अयमात्मा ब्रह्म। अत्र तत्त्वमसि इत्यनेन स्वरूपैक्यपर वाक्यमिदं।
स्वरूपैक्यपरम् इति ते वदन्ति शाङ्कराः तत्त्वमसि इति। अत्र वयं किं वदामः इति चेत् तत्त्वमसि इत्यनेन स्वरूपैक्यं नोच्यते, विशिष्टैक्यम् उच्यते इत्येव वदामः। विशिष्टैक्यमेव अत्र उच्यते इति। अतः तत्त्वमसि इति साधारणतया अभेदशास्त्रमिदम्। तदनन्तरम् अयमात्मा ब्रह्म इति, अयम् आत्मा जीवः ब्रह्मैव इति अभेदबोधकं शास्त्रम्। जीवब्रह्मणोः अभेदबोधकं शास्त्रमिदम्। तदुच्यते अत्र अयमात्मा ब्रह्म। अनन्तरं घटकश्रुतिः उच्यते। य आत्मनितिष्ठन् आत्मनो अन्तरः यमात्मानवेद यस्यात्मा शरीरं य आत्मानमन्तरो यमेति सत आत्मा अन्तर्यामी अमृतः इत्युच्यते। अनेन अन्तर्यामी ब्राह्मणेन अत्र शरीरात्मभावः बोधितः। अनेन शरीरात्मभावेनैव अत्र भेदाभेदश्रुत्योः विरोधोऽपि अत्र शान्तः भवति। तदुक्तम् अधिकरणसारावणो आचार्यैः अंशाधिकरणे जीवात् अत्यन्त भिन्नः पर इति बहुधा व्याहरः सूत्रकारः भेदाभेद श्रुतीनां घटकनिगमतः शास्त्रवञ्च व्यपोढम् इत्युक्तम्। शास्त्रवञ्च परिहृतम् अस्माभिः घटकनिगमतः इत्युक्तम्। अतः घटकश्रुत्या अत्र विरोधः, भेदाभेदश्रुतीनां विरोधः तावत् अत्र परिहृतो भवति इत्युच्यते। एवञ्च यमयति सदा आत्मा अन्तर्यामी अमृतः इति। एवं येन सर्वभूतान्तरात्मा अपगतपात्मा दिव्यः देवः एकः नारायणः इत्युच्यते। नारायणशब्दश्रवणेन स्वकालो वृणति। अत्र किमुच्यते इति चेत् देवतापारम्यम् अत्र उच्यते। एकः इत्युच्यते। एकः इत्यनेन अत्र नारायणशब्देनैव एकत्वं प्रतिपादितं, देवशब्देनैव एकत्वं प्रतिपादितं। तर्हि सर्वभूता एषः सर्वभूतान्तरात्मा अपगतपात्मा दिव्यः देवः नारायणः षड् शब्दाः सन्ति। सर्वत्रापि एकवचनमेव। अनेनैव एकत्वं ज्ञातं खलु। पुनः एकः इति किमर्थम् इति चेत् न तत्समस्याप्यधिकस्य दृश्यते इत्यादि वाक्यसिद्धः तस्य पारम्यं तावत् एकशब्देन स्थाप्यते इत्युच्यते। अतः एषः एको नारायणः इति। तदनन्तरं तमेदं वेदानुवचनेन ब्राह्मणाः विदरन्ति यज्ञेन दानेन तपसा अनाशकेन इत्यस्ति। अत्र ब्राह्मणाः विविदरन्ति इति। इतरे किं वदन्ति विविदरन्ति इत्यनेन वेदन इच्छायामेव कर्मणां साधनत्वं न तु वेदने इति। वेदने साधनत्वं नास्ति परन्तु वेदन इच्छायामेव साधनत्वम् इति केचन वदन्ति। परन्तु तदर्थमेव अत्र भगवता भाष्यकृतः एवं श्रीदेशिकचरणैः शतप्रकाशिकाचार्यैश्च अत्र असिना जिगांसति इत्युच्यते, अश्वेन जिगमषति इत्युच्यते। तत्र गमन इच्छायां साधनत्वं वा अश्वस्य अथवा गमनेपि साधनत्वम् एवं गमनेच्छायामपि साधनत्वम् एवं वा उभयत्रापि साधनत्वम् अन्वेति उत इच्छायां मात्रं साधनत्वम् इत्युक्त्वा उभयत्रापि साधनत्वम् अन्वेत्येव इत्येव अङ्गीकृतं सिद्धान्ते। लोके एवमेव भवति। एवमेव अत्र द्विविधायामपि साधनत्वं कर्मणः एवम् अस्यापि भवति। कस्यापि वेदनेपि उपासनेपि अत्र भवत्येव साधनत्वं कर्मणाः। तदुच्यते तमेदं वेदानुवचनेन ब्राह्मणाः विविदरन्ति यज्ञेन दानेन तपसा अनाशकेन। अनाशकशब्दस्य उपनिषद्भाष्यकारैः द्वौ अर्थौ वर्णितौ। एकः अर्थः उपवासः इति, अपरः अर्थः अनभिसंवितफलेन इत्यर्थः। अनभिसंवितफलेन इति अथवा अत्र उपवासः इति वा अर्थः, उपवासेन इत्यर्थो वा इत्युच्यते। तदस्तु अनाशकेन। अनन्तरं ब्रह्मविनाप्नोति परम् इत्युच्यते।
ब्रह्मविदाप्नोति परम् इत्यनेन ब्रह्म ब्रह्मवित् आप्नोति परम् इति स्वीकार्यम्। ब्रह्मशब्देन अत्र ब्रह्मस्वरूपं, ब्रह्मवित् इत्यनेन उपासकस्वरूपं, ब्रह्मवित् इत्यनेनैव उपासनस्वरूपम्, आप्नोति इत्यनेन प्राप्तिः, परम् इत्यनेन प्राप्यम्। एतत् सर्वम् उक्तं भवति इति अयमर्थः अत्र। अनन्तरं तमेवं विद्वान् अमृत इह भवति। इह भवति नाम इह इत्यनेन जीवन्मुक्तिवादः तैः उक्तः। अत्र जीवन्मुक्तिवादः न भवति इति अत्र स्थाप्यते। नान्यः पन्थः अयनाय विद्यते। मार्गान्तरं नास्ति। तत्प्राप्तये भगवानेव भगवत् उपाये उपासनात्मकं ज्ञानमेव तत्प्राप्त्युपायत्वेन अङ्गीक्रियते, यदर्थकिमपि नास्ति इत्युच्यते इत्यादिकम् इति। एवञ्च अत्र जीवस्वरूपं परमात्मस्वरूपं तयोः स्वभावविशेषाः, अनन्तरं तत्र उपासनस्वरूपं कीदृशं, तत्र प्रमाणानि किं किं भवन्ति, एतत् सर्वं संगृह्य अनुगृहीतम् आचार्यैः। अस्मद्गुरुपरम्परायै नमः। अधुना यदि सन्देहाः भवन्ति कृपया पृच्छन्तु। यस्य कस्यापि प्रश्नचिकीर्षा अस्ति चेत् आचार्याणां सविधे प्रष्टुं शक्नुवन्ति ते। डॉक्टर सुभाष चंद्र झा पृच्छन्तु आचार्य। कथयन्तु आचार्याः। प्रश्नः अस्ति वा, सन्देहः अस्ति वा? नैव न कोऽपि प्रश्नः, न कोऽपि प्रश्नः। धन्यवादः। नमो नमः। महोदय नमो नमः। तत्र रामानुज सिद्धान्तमते ब्रह्मणः स्वरूपं किमिति मम प्रश्नः अस्ति। आचार्याः श्रीमन्तः म्यूट् मध्ये वर्तन्ते। तेषां प्रश्नः रामानुजसिद्धान्ते ब्रह्मणः स्वरूपं कथमिति पृच्छन्ति। ब्रह्मणः स्वरूपं कथमिति नाम अर्थः नैव अवगम्यते। पूर्वे उक्तम्। आरम्भे एव अशेषजगद्वस्तु शेषिणे शेषशायिने इत्यनेन श्लोकेनैव अत्र सर्वशेषित्वं सर्वशरीरित्वम् एवं सत्यं ज्ञानमनन्तं ब्रह्म इति वाक्योक्तं सत्यत्वं ज्ञानत्वम् अनन्तत्वम् एतत् सर्वविशिष्टं ब्रह्म इत्युक्तम्। अतः अनन्तत्वम् इत्यनेन देशतः कालतः वस्तुतः परिच्छेदराहित्यम् इत्युक्तम्। एतादृशं रूपं ब्रह्मणः भवति। ब्रह्म विभु, ब्रह्म ज्ञानैकस्वरूपम्, आनन्दैकस्वरूपं, ब्रह्म सत्यं भवति, ब्रह्म अनन्तं भवति, एवं ब्रह्म सर्वकारणं भवति इत्येवं रीत्या उच्यते। एवं सर्वशेषित्वं सर्वशरीरित्वम् इति न्यायसिद्धान्तने बहूनि लक्षणानि प्रतिपादितानि आचार्यैः। अत्र चेतनत्वे सति सर्वशेषित्वं, सर्वशेषित्वे सति सर्वशरीरित्वम्, एवं विभुत्वे सति चेतनत्वम्, एवं रीत्या बहूनि लक्षणानि प्रतिपादितानि न्यायसिद्धान्तने श्रीमद्वेदान्तदेशिकैः। एवं स्वरूपं बहु भवति। तत्र मुख्यं स्वरूपं तु सत्यं ज्ञानमनन्तं ब्रह्म इत्यनेन वाक्येन यद् अवगतं तदेव स्वरूपम् इत्युच्यते आचार्य। धन्यवादः। सत्यं ज्ञानम् अनन्तं ब्रह्म तत्तु अद्वैत वेदान्ति नयमतिभिः सत्यं ज्ञानम् अनन्तं ब्रह्म। तर्हि रामानुजमते अद्वैत मतयोः भेदः कुत्र अस्ति? तत्तु अद्वैतं वेदान्तमस्ति। अत्र सत्यं ज्ञानमनन्तं ब्रह्म इति वाक्यम् उभाभ्यामपि अङ्गीकृतम्।
परन्तु वयं सत्यशब्देन यः अर्थः उच्यते साक्षात् यः अर्थः अवगम्यते तमेव अर्थम् अङ्गीकुर्मः। परन्तु शाङ्करपक्षे तु एवम् अद्वैतमते एवं नास्ति। व्यावृत्तिरूपमेव स्वरूपम् इति वदन्ति ते। व्यावृत्तिरूपं नाम अत्र पश्यन्तु, ब्रह्मणः निर्विशेषत्वम् अङ्गीकृतं तैः। नैर्गुण्यमेव खलु अङ्गीक्रियते। नैर्गुण्यम् अङ्गीक्रियते चेत् सत्यत्वं, ज्ञानत्वम्, अनन्तत्वम् इति उच्यते चेत् तदानीं गुणाः अङ्गीकृताः स्युः। तद् निराकरणार्थं ते किं वदन्ति नाम व्यावृत्तिरेव, व्यावृत्तिस्वरूपमेव तत्र नाम सत्यम् इति उच्यते चेत् जडद्रव्यात् व्यावृत्त ब्रह्मस्वरूपम् इत्युच्यते। ज्ञानम् इति चेत् अस्वयं प्रकाशात् वस्तुनः व्यावृत्तं ब्रह्मस्वरूपम्। अनन्तम् इत्युच्यते चेत् अत्र व्यवच्छेद्यात् नाम परिच्छिन्न वस्तुनः व्यावृत्तं ब्रह्मस्वरूपम् स्वरूपमेव तत्र उच्यते तैः। वयम् एवं नैव वदामः सत्यत्वम्, सत्यत्वमिति गुणविशेषः एव, ज्ञानत्वं गुणविशेषः एव, अनन्तत्वं गुणविशेषः एव, एवमेव वयम् अङ्गीकुर्मः। अतः सर्वं कल्याणगुणजातम् अस्माभिः अङ्गीकृतम्। अद्वैतमते तु कल्याणगुणाकरत्वं नैव अङ्गीकृतं, निर्गुणत्वमेव खलु। निर्गुणं ब्रह्म निर्गुणोपासनम् इत्येव तैः उच्यते। अतः अस्माकं सिद्धान्ते एवमस्ति व्यवस्था। अवगतः आचार्यः? अग्रिमाः ये केऽपि सन्ति वा? प्रश्नान् प्रष्टुं सन्ति चेत् पृच्छन्तु कृपया। आचार्यः, तर्हि अत्र विरामः स्वीक्रियते। श्वः कदा भविष्यति? 3 वादने, मध्याह्ने 3 वादने। 3 वादने। एवम्। अस्तु। एतावता अद्य पाठः समाप्यते। अद्य पाठितवद्भ्यः गुरुचरणेभ्यः धन्यवादं वितीर्य अत्र विरम्यते। श्वः मध्याह्ने 3 वादने पुनः पाठः भविष्यति। धन्यवादाः। धन्यवादाः आचार्याः। धन्यवादाः। सर्वेभ्यः धन्यवादाः, प्रणामाश्च। धन्यवादाः, नमस्कारः।